ചാശധൃത കിച്ചി കാ വിതത്തി സലന് മകരകുണ്ഡലം ഹാരളവനമാലി കാലിതമംഗരാഗനസൗരഭം പീതചേലധൃത കാഞ്ചി കാഞ്ചിതം ഉദഞ്ചം ശുമണി केलि परिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डले कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डलेथ परिमण्डले अन्तरासकलसुन्दरीयुगलम् इन्दिरारमणसञ्चरन् मञ्जुला तदनुरासकेलिमयि कञ्जनाभसमुपाददाः वासुदेव तव वा भासमानमिह रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितम् आकलय्य कुतुकाकुला विलासपेशल समावृता, नाकतो युगपदागता, वियति वेगतोत सुरमण्डली वेणुनादकृत गानराग, गतियोजना मृदुपादपातकृत तालमेलन मनोहरम् पाणिसङ्कणितकङ्कणं च मुहुरं सलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरषडम्बरम् श्रद्धया तार तार मधुरस्वरे नर्तनेथ ललिताङ्गहार उलिताङ्गहारमणिभूषणे संमदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदां कुलम् चिन्मये त्वयि निलीयमानमिव संमुमोह सवदूकुलं स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समबलम्बते स्म तव काचिदाचलितकुन्तला नवपटीरसार घनसौरभं वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुपुलकाङ्कुरम् कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिराविवृतिमन्दिरं भुवनसुन्दरं इनटनान्तरे त्वामवाप्य ददुरङ्गना किमुन संमदोन्मद दशान्तरम् गानमीशविरतं क्रमेण किल वाद्यमेलनमुपारतं ब्रह्मसम्मदरसाकुलास्सदसि केवलं न तुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुली ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे मोदसीं निभुवनं विलाप्य विरतिं समाप्य च ततो विभो केलिसंवृदितनिर्मलाङ्गनवघर्मलेशुभगात्मना मन्मथासहन चेतसां पशुपयोषितां तावदाकलित मूर्तिरादधित मारवीर परमोत्सवान् केलिभेद परिलोलिताभिरति लालिताभिरबलाभिः स्वैरमीश सूरजापयसि चारुणामविरतिं वृधा काननेऽपि च विसारि शीतल किशोरमारुतमनोहरे सूनसौरभमये विलेसित विलासिनीशत विमोहनम् कामिनीरितिः यामिनीषु खलु कामनीय कनिधे भवान् पूर्णसंमदरसाणवं कमपि योगिगम्यमनुभावयन् ब्रह्मशङ्करमुखान् अपिह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीयरूप कमनीय कृष्णा परिपाहिमा भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहिमा भक्तलोकगमनीयरूप कमनीय कृष्णा പാരായണ നാരായണ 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 नारायण नारायण श्रीकृष्णार्पणमस्तु